भगवते वासुदेवाय। कृष्णं नारायणं वन्दे, कृष्णं वन्दे व्रजप्रियं, कृष्णं द्वैपायनं वन्दे, कृष्णं वन्दे पृथासुतम्। नमो नमः। श्रीमद्भागवत महापुराणस्य अध्ययनार्थम् अस्मिन् उपक्रमे भवतां हार्दं स्वागतम्। गतपाठे वयं पञ्चमं षष्ठं च श्लोकं पठितवन्तः। अस्मिन् पाठे सप्तमम् अष्टमं च श्लोकं पठिष्यामः। श्रीकृष्णप्राप्तिकरं शश्वत्साधनम्। श्रेयसां यद्भवेत् श्रेयः, पावनानां च पावनम्, कृष्णप्राप्तिकरं शश्वत् साधनं तद्वदाधुना। पदच्छेदः। श्रेयसां यद् भवेत् श्रेयः, पावनानां च पावनं, कृष्णप्राप्तिकरं शश्वत् साधनं तद् वद अधुना। पदपरिचयः भावार्थः च। श्रेयसाम् इति सकारान्त नपुंसकलिङ्गस्य श्रेयस् इति शब्दस्य षष्ठी विभक्तेः बहुवचनान्तं रूपं कल्याणकारिणाम् इति भावः। यद् इति सर्वनाम्नः दकारान्त नपुंसकलिङ्गस्य यद् इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं यत् साधनम् इति भावः। भवेत् इति भूसत्तायाम् इति परस्मैपदिनः धातोः कर्तरि विधिलिङ्लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपं स्यात् इति भावः। श्रेयः इति सकारान्त नपुंसकलिङ्गस्य श्रेयस् इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं कल्याणकारि इति भावः। पावनानाम् इति अकारान्त नपुंसकलिङ्गस्य पावन इति शब्दस्य षष्ठी विभक्तेः बहुवचनान्तं रूपं पवित्रकारिणाम् इति भावः। च इति अव्ययम् एवञ्च इति भावः। पावनम् इति अकारान्त नपुंसकलिङ्गस्य पावन इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं पवित्रकारि इति भावः। कृष्णप्राप्तिकरम् इति अकारान्त नपुंसकलिङ्गस्य कृष्णप्राप्तिकर इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपं श्रीकृष्णस्य प्राप्तिकरम् इति भावः। शश्वत् इति अव्ययम् शाश्वतम् इति भावः। साधनम् इति अकारान्त नपुंसकलिङ्गस्य साधन इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपम् उपायम् इति भावः। तद् इति सर्वनाम्नः दकारान्त नपुंसकलिङ्गस्य तद् इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपम् तत्साधनम् इति भावः।
वद इति वदव्यक्तायां वाचि इति परस्मैपदिनः धातोः कर्तरि लोट्लकारस्य मध्यमपुरुषस्य एकवचनान्तं रूपं कथय इति भावः। अधुना इति अव्ययम्, इदानीम् इति भावः। अन्वयः यत् श्रेयसां श्रेयः भवेत्, पावनानां पावनञ्च भवेत्, तत् कृष्णप्राप्तिकरं शश्वत् साधनम् अधुना वद। भावार्थः यत् कल्याणकारिषु अत्यन्तं कल्याणकारी भवेत्, यच्च पवित्रकारिषु अत्यन्तं पवित्रकारी भवेत्, भगवतः श्रीकृष्णस्य प्राप्तिकरं तत् शाश्वतं साधनम् इदानीं भवान् मां वदतु। भावार्थ जो कल्याण करने वालों में अत्यंत कल्याणकारी हो और जो पवित्र करने वालों में अत्यंत पवित्र करने वाला हो, भगवान श्री कृष्ण की प्राप्ति कराने वाले उस शाश्वत साधन को इस समय आप हमें बतलाइए। प्रीतः गुरुः योगी दुर्लभं वैकुंठं प्रयच्छति, चिन्तामणिर्लोकसुखं सुरद्रुः स्वर्गसम्पदं प्रयच्छति गुरुः प्रीतो वैकुंठं योगी दुर्लभम्। पदच्छेदः चिन्तामणिः लोकसुखं सुरद्रुः स्वर्गसम्पदं प्रयच्छति गुरुः प्रीतः वैकुंठं योगी दुर्लभम्। पदपरिचयः भावार्थः च चिन्तामणिः इति इकारान्त पुंलिङ्गस्य चिन्तामणि इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपम्। मणिरिव चिन्तायां सर्वकामप्रदः इति भावः। लोकसुखम् इति अकारान्त नपुंसकलिङ्गस्य लोकसुख इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपम्। लौकिकं सुखम् इति भावः। सुरद्रुः इति उकारान्त पुंलिङ्गस्य सुरद्रु इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपम्। कल्पद्रुमः इति भावः। स्वर्गसम्पदम् इति दकारान्त स्त्रीलिङ्गस्य स्वर्गसम्पद् इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपम्। स्वर्गस्य सम्पत्तिम् इति भावः। प्रयच्छति इति प्र उपसर्गपूर्वकस्य दानदाने इति परस्मैपदिनः धातोः कर्तरि लट्लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपम्। प्रददाति इति भावः। गुरुः इति उकारान्त पुंलिङ्गस्य गुरु इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपम्। आचार्यः इति भावः। प्रीतः इति अकारान्त पुंलिङ्गस्य प्रीत इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपम्। प्रसन्नः इति भावः। वैकुंठम् इति अकारान्त पुंलिङ्गस्य वैकुंठ इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपम्। वैकुंठधाम इति भावः। योगी दुर्लभम् इति अकारान्त पुंलिङ्गस्य योगी दुर्लभ इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपम्। योगिनां दुर्लभम्
इति भावः। अन्वयः चिन्तामणिः लोकसुखं प्रयच्छति, सुरद्रुः स्वर्गसम्पदं प्रयच्छति, किन्तु प्रीतः गुरुः योगिदुर्लभं वैकुण्ठं प्रयच्छति। भावार्थः चिन्तामणिः केवलं लौकिकं सुखं प्रयच्छति, तथा च स्वर्गे विद्यमानः कल्पद्रुमः केवलं स्वर्गस्य सम्पत्तिं प्रददाति, किन्तु प्रसन्नः गुरुः योगिनाम् अपि दुर्लभं वैकुण्ठधाम प्रददाति। भावप्रकाशः संसारे एतत् प्रख्यातम् अस्ति यत् चिन्तामणिः तादृशः मणिः अस्ति यस्य समक्षं मनुष्यः यत् किमपि सांसारिकं वस्तु चिन्तयति, मणिः तद्वस्तु तस्मै आराधकाय प्रददाति। तथा च स्वर्गलोके एव प्राप्यमाणः कल्पद्रुमः तादृशः द्रुमः अस्ति यस्य अधः गत्वा स्वर्गीयः यः कश्चिदपि जीवः यत् किमपि कामयते तस्य तां कामनां सः कल्पद्रुमः पूरयति। स्वर्गे प्राप्यमाणानि सर्वाणि वस्तूनि प्रदातुं सः समर्थः वर्तते, किन्तु गुरोः महिमा चिन्तामणेः कल्पद्रुमाच्च अधिकः वर्तते। चिन्तामणेः अथवा कल्पद्रुमात् वैकुण्ठस्य प्राप्तिः नैव शक्यते, किन्तु शिष्यस्य सेवया प्रसन्नः गुरुः शिष्याय तादृशं ज्ञानं प्रददाति येन सः शिष्यः तद् वैकुण्ठधाम अपि प्राप्नोति यत् वैकुण्ठधाम योगिनः प्रयासं कृत्वा अपि न प्राप्नुवन्ति। भावार्थ चिन्तामणि केवल लौकिक सुख प्रदान करती है तथा स्वर्ग में विद्यमान कल्पद्रुम स्वर्ग की संपत्ति प्रदान करता है, किंतु प्रसन्न हुए गुरु योगियों के लिए दुर्लभ वैकुंठ धाम प्रदान कर देते हैं। भाव प्रकाश संसार में यह प्रख्यात है कि चिंतामणि एक ऐसी मणि है कि उसके समक्ष मनुष्य जिस किसी भी सांसारिक वस्तु को प्राप्त करना चाहता है उसे वह मणि अपने आराधक को प्रदान कर देती है, तथा स्वर्गलोक में ही पाया जाने वाला कल्पवृक्ष ऐसा वृक्ष है जिसके नीचे जाकर कोई भी स्वर्गीय जीव जो भी कामना करता है उसकी उस कामना को वह कल्पवृक्ष पूर्ण कर देता है। स्वर्ग में प्राप्त होने वाली सभी वस्तुओं को वह प्रदान करने में समर्थ है, किंतु गुरु की महिमा चिंतामणि और कल्पवृक्ष इन दोनों से अधिक है। चिंतामणि अथवा कल्पवृक्ष से वैकुंठ की प्राप्ति नहीं हो सकती है, किंतु शिष्य की सेवा से प्रसन्न होकर गुरु शिष्य को ऐसा ज्ञान प्रदान कर देते हैं कि वह शिष्य उस वैकुंठ धाम को भी प्राप्त कर लेता है जिस वैकुंठ धाम को योगीजन प्रयास करके भी प्राप्त नहीं कर पाते हैं। अस्मिन् पाठे वयं सप्तमम् अष्टमं च श्लोकं पठितवन्तः। अग्रिमे पाठे नवमं दशमं च श्लोकं पठिष्यामः। इयं भगवतः श्रीहरेः वाङ्मयी मूर्तिः, अतः अस्याः पूजा अपि वाङ्मयी एव भवेत् इति हेतोः अयम् उपक्रमः संकल्पितः वर्तते।
भगवतः अस्यां वाङ्मयपूजायां सर्वेऽपि हरिभक्ताः संलग्नाः भवेयुः। शान्तिमन्त्रं वदामः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः।